ओम श्री परमात्मने नमः। अथ चतुर्थोऽध्यायः ज्ञानकर्म संन्यास योगः। श्री भगवानुवाच इमौ विवस्वते योगम् प्रोक्तवानहमव्ययम् विवस् विवस्वान्मनवे प्राह मनुरीक्ष्या कवे ब्रवीत्। एवं परस्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं हेतुरुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतत् विजानीयाम् त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहौ वेदवर् सर्वाणि न त्वौ वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवयो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नेति मामेति सोऽर्जुन। वीतराग भय क्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञान तपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्धये कर्तारमव्ययम्। न मां कर्माणि लिप्यन्ति न मे कर्मफले स्पृहा इति मायोऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। कर्मणो ह्यप्य बोद्धव्यं च विकर्मणः
अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यः कर्म यः पश्यत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुद्धा त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा व्यक्तसर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभः सन्तुष्टः द्वन्द्वातीता विमत्सरः समसिद्धा सिद्धावसिद्धौ च कृतवापि न निबध्यते गतसङ्कस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरः कर्म याचरतः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितौ वृताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदः यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनम् नायल्लोकोऽस्य यज्ञस्य कृतोऽन्यः कुरु सत्तम एवं बहुविधा यज्ञाः विदता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् न एवं ज्ञात्वा विमोक्ष्यते श्रेयान् द्रव्यमयाद् यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवैयास्यसि पाण्डव येन भूतान्यशेषेण
द्रक्ष्यस्यात्मन्यतो मयि अपि चेतसि पापेभ्यः सर्वेभ्यः पापकृत्तमं सर्वज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथैधांसि समिद्धाग्निः भस्मसात् कृतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कृते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्चाश्रद्धदानश्च संशयात्मा विनश्यति नायल्लोकास्मि न परः न्यायल्लोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्न संशयः आत्मन्वन्तन्न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूत ऋतज्ञान सिनात्मनः चित्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। ॐ श्री परमात्मने नमः। अथ पंचमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संशसि यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकराबुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयस्य नियसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यासितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्यै प्राप्यते स्थानं तत् योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् स्वशन् प्रलपन् विसृजन् गृह्णन्
उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रविमम्भसा कायेन मनसा बुद्ध्या कै केव केवलै केवलै केवलैरिन्द्रियरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वामशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिक्रीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखौ वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वन्न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगम् स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापम् न चैव सकृतौ विभुः अज्ञानेनावृतज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तज्ज्ञानं येषानाशितमात्मनः तेषाम् आदित्यवज्ञानं प्रकाशयति तत्परम् तद्बुद्धयस्तदत्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्या विनय संपन्ने ब्राह्मणे कविहस्तिनि शुनि चैव स्वपाके च पंडिता समदर्शिनः इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नोद्वजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः स्पर्शेव सक्तात्मा विन्धयात्मनि यत्सुखं सब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हिं संस्पर्शजा भोगाः दुःखयोनेव एव ते आद्यन्वन्तः कौन्तेय न तेषु रमते बुद्धः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवौ वेगं तयुक्तः स सुखी नरः योऽन्तः सुकोऽन्तरारामः तथान्तर्ज्योतिरेव यः स यो हि ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं मृतयक्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः
कामक्रोधवियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिर्भाग्यां चैवान्तरे भ्रुवोः प्राणापानसमौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विहते च भयक्रोधः यस्सदा मुक्त एव सः भोक्तारयज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मा शान्ति पृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। ओम श्री परमात्मने नमः। अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्री भगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः ससन्न्यासिनयो च योगी च न निराग्निर्न चाक्रियः यसन्न्यासमिति प्राहुः योगं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन आरुरुक्षो मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्थोच्यते उत्तरेतात्मनात्मानं नात्मानमवसाधयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मशत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोगो ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त युज्यते योगी कमलोष्टाश्मकाञ्चनः सुगृन्मित्रर्युदासीनमध्यस्थश्रेष्ठ्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्वशिष्यते योगी युज्ञीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं चैलाचिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियः प्रियः उपविश्यासने युञ्ज्यात्
योगमात्मविशुद्धये समङ्कायक्षिरो ग्रीवं धारयन्न चलस्थिरः सम्प्रक्ष्य नासिकाग्रं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचर्यवृते स्थितः मनः संयम्य सम्मच्चित्तः युक्तस्मा आसीत् मत्परः युज्जनेवं तदात्मानं योगी नियतमानसः शान्तिं निर्वाण परमां मत्संस्थाबद्धि गच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्त मनश्नतः न चाति स्वप्नशीलस्य जाग्रतो चैव चार्जुन युक्तहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा यदा विनियतं चित्तं यात्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युज्यते तदा यथा दीपो निवातस्तः नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परस्मते चित्तं निरुद्धं योगसेवया यत्र सेवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमाप्यनि यन्तिकौ यत्तद् बुद्धग्राह्यमतीन्द्रियं वेति यत्र न चैवायं स्थितश्चलति तत्त्वतः यल्लब्ध्वा चापरल्लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि चालयते तौ विद्या संयोगै वियोगै योगसंश्रितम् सनिश्चयेन योक्तव्यः योः निर्विष्णचेतसा संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनस्यैवेन्द्रियः ग्रामं विनियम्य समन्ततः शनैश्चनैः रूप परमेद बुद्ध्या गृहीत्य शनै रूप में बुद्ध्या गृहीतया आत्मसंस्थितः मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो नश्चरति मनश्चञ्चलमास्थिरं ततस्ततो नियम एतद् आत्मन्येव वशन्नयेत् प्रशान्तमनसः ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं
ब्रह्मभूतमकल्मषम् युज्यन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितौ यो मां भजत्येकत्वमाश्रितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौ कम्प्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच यो योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि संचलं हि मनः कृष्ण प्रमाथि फलवदृदं तस्याहं निग्रहं मन्ये वयोरिव सदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गुह्यते असंयतात्मना योगः दुष्प्राप्य इति मे मतिः वशयात्मना तु यतता शक्योपाप्तुमुपायतः अर्जुन उवाच अयति श्रद्धयोपेतः योगाञ्चलितमानसः अप्राप्य योगसंसिद्धिं काङ्गतिं कृष्ण गच्छति कच्चिन्नो भय विभ्राष्टः छिन्नारम् इव छिन्ना ब्रह्ममिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मण पथि एतन्मे संशयं कृष्ण चेतुमर्हस्य चेतसः त्वदन्यः संशयस्यास्य चेता न ह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृता लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमताङ्ग्रेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् तत्र तन्बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः
जिज्ञासुरपि योगस्य शब्द शब्दब्रह्माति वर्तते प्रयत्नात् यतमानस्तु योगी किल्बिषः अनेकजन्म संसिद्धः ततो याति पराङ्गतिम् तपस् तपस्विभ्योऽधिको योगी ज्ञानीभ्योऽपि मतोऽधिकः कर्मभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धवान् भजते यो मां तमे युक्ततमो मतः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः।